ஸ்ரீ குருபியோ குருபியூனம் அனைவருக்கும் நமஸ்காரம் அறுநூறு வருடங்களுக்கு முன் வேலூருக்கு அருகில் திருவிருஞ்சிபுரம் என்னும் ஊரில் அடையபுளம் என்னும் கிராமத்தில் பிறந்தவர் சிறந்த அத்வைதி சிவ வைஷ்ணவற்றவர் இவர் நூறுக்கும் மேற்பட்ட நூல்கள் இயற்றி அருளியுள்ளார் ஸ்ரீ அப்பய தீட்சிதர் அவர்கள் ஒரு சமயம் கார்த்திகை தீப தரிசனத்திற்காக திருவண்ணாமலை சென்றிருந்தார் அங்கு தேயுலிங்கமான ஸ்ரீ அருணாச்சலேஸ்வரரை தரிசித்து சில நாட்கள் தங்கியிருந்த போது அவருக்கு பீத்த ஜுவரம் எனும் ஜுவரம் வந்ததாம் அந்த நிலையில் அபீத்த குஜாம்பா என்ற திருநாமத்துடன் அங்கு எழுந்தள்ளியுள்ள அம்பிகையை எட்டு ஸ்லோகங்களால் துதித்தார் உடனே அந்த அவரை விட்டு அகன்றது இந்த எட்டு ஸ்லோகங்களும் அபீத்த குஜாம்பா ஸ்தவம் என்ற பெயரில் வழங்கப்படுகின்றன இக்காலத்திலும் கை கண்ட பலனை அளிக்கும் இந்த ஸ்துதியை சொல்பவர்களுக்கு சக்கல வியாதிகளும் நீங்கும் ஜுவரத்தில் இருப்பவர் பக்கத்தில் இதை ஜபித்தால் ஜுவரம் நீங்கிவிடும் வேண்டியது நம்பிக்கை ஒன்று மட்டுமே ஸ்லோகத்தை பார்க்கலாம் அபீத் कुचाम्बास्तवः आनन्दसिन्धुलहरीम् अमृतांशुमौलेरासेविनामृतनिर्मितवर्तिमक्ष्णोः आनन्दवल्लि विततेरमृतार्द्रगुच्छम् अम्ब स्मराम्यघम् अपीत कुचे व पुस्ते निर्निद्रकोकणदकोमलकान्तमम्ब नित्यं सुदानिकरवर्षि पदं त्वदीयं मूर्छाकरज्वररुजा ममतापितस्य मूर्निक्षणं सकृदपीतकुचे निदेहि शीतांशुकोटिसुषमाशिशिरैः कटाक्षैः अव्याजभूतकरुणारसपूरपूर्णैः कर्पूरदूलिमिव दिक्षु समाकिरद्भिः अम्बक्षणं स्नपय आविर्भवक्षणमपीतकुचे पुरस्तात् अम्बज्वरेण महता ममतापितस्य येन त्वदङ्घ्रिरुचिजालसुधाप्रवाहे मग्नस्तदैव त्यजेयम् नानाविदैर्नलिनजातलिपिप्रक्लृप्तैः ना क्षुभितैर्ज्वराद्यैः आश्वासय क्षणमपीतकुचेकराग्र क्रीडाकणकनकहल्लकसौरभेन कण्ठे विष विशं, विषमुचो भुजगपर्दे पार्श्वे च भूतपतयः प्रमताश्च भीमाः शोणाचलेशमुपसृत्य भजेत को वा न स्यात् यदि सन्निधानम् शक्तिर्जगज्जनपालनभञ्जनेषु भोगेषु दिव्यमखिषी तरुणेन्दुमौलेः सिद्धिः करप्रणयिनी तव सन्निधानं यन्नासि तस्य तदपीतकुचे न जाने त्वं भैरव प्रलयभैरवताण्डवानां त्वं शेषिणि सखरि दातृचराचराणां त्वं मोचिनी सकलसंस्कृतिजालकाणां त्वां ब्रह्मसंविदमपि तकुचे नमामि आनन्दसिन्धुलहरीमृतांशु मौलेरासेविनामृत निर्मित वर्त्निमक्ष्णोः आनन्दवल्लिविततेरमृतार्द्रगुच्छम् अम्ब स्मराम्य कमपीतकुचेव पुस्ते निर्निद्रकोकनदकोमलकान्तमम्ब नित्यं सुधानिकरवर्षि पदं त्वदीयं मूर्छाकरज्वररु पि तस्य मूर्निक्षणं सकृदपीतकुचे निदेहि शीतांशुकोटिसुषमाशिशिरैः कटाक्षैः अव्याजभूतकरुणारसपूरपूर्णैः कर्पूरदूलिमिव दिक्षु समाकिरद्भिः अम्बक्षणं स्नपय मामरुणाद्रिमान्ये आविर्भवक्षणमपीतकुचे पुरस्तात् अम्बज्वरेण मकता ममतापि तस्य येन मग्नस्तदैव तनुतापममुं त्यजेयम् नानाविधै नलिनजातलिपि ना प्रक्लृप्तैः आनीतमूर्छमधिकं क्षुभितैर्ज्वराध्यैः आश्वासयक्षणमपितुचीकराग्र क्रीडाकण कनकहल्लकसौरभेन कण्ठे विषं विषमुचो भुजगः कपर्दे पार्श्वे च भूतपतयः प्रमता शभिमाः शोणाचलेशमुपसृत्य भजेत को वा न यदि सन्निधानम् शक्तिर्जगज्जनपालनभञ्जनेषु भोगेषु दिव्यमहिषी तरुणेन्दुमौलेः सिद्धिः करप्रणयिनि तव सन्निधानं यन्नासि तस्य तदपीतकुचेन जाने त्वं साक्षिणि प्रलयभैरवताण्डवानाम् त्वं शेषिनि सखरि दातृचराचरा संविदमपि तकुचे नमामि आनन्दसिन्धुलहरीमृतांशु मौलेरासेविनामृत निर्मित वर्त्निमक्ष्णोः आनन्दवल्लिविततेरमृतार्द्रगुच्छम् अम्ब स्मराम्यकमपि ेव पुस्ते निर्निद्रकोकनदकोमलकान्तमम्ब नित्यं सुदानिकरवर्षि पदं त्वदीयम् मूर्च्छाकरज्वररुजा ममतापि तस्य मूर्निक्षणं सकृदपीतकुचे निदेहि शीतांशुकोटिसुषमाशिशिरैः कटाक्षैः अव्याजभूतकरुणारसपूरपूर्णैः कर्पूरदूलिमिव दिक्षु समाकिरद्भिः अम्बक्षणं स्नपय मामरुणाद्रिमान्ये आविर्भवक्षणमपीतकुचे पुरस्तात् अम्बज्वरेण मकता ममतापि तस्य येन मग्नस्तदैव तनुतापममुं त्यजेयम् नानाविधै नलिनजातलिपिप्रक्लृप्तैः ना आनीतमूर्छमधिकं क्षुभितैज्वराध्यैः आश्वासय क्षणमपितकुचे कराग्र क्रीडाकण कनकहल्लकसौरभेन कण्ठे विषं विषमुचो भुजगः कपर्दे पार्श्वे च भूतपतयः प्रमता श शोणाचलेशमुपसृत्य भजेत को वा न स्यात् यदि सन्निधानम् शक्तिर्जगज्जनपालनभञ्जनेषु भोगेषु दिव्यमहिषी तरुणेन्दुमौलेः सिद्धिः करप्रणयिनि तव सन्निधानं यन्नासि तस्य तदपीतकुचेन जाने त्वं साक्षिणि प्रलयभैरवताण्डवानाम् त्वं शेषिणि सखरि त्वं मोचिनी सकलसंस्कृतिजालकानां त्वां ब्रह्म संविदमपीतकुचे नमामि इति श्री अपि दीक्षितेन्द्रः कृत श्री अपितकुचाम्बास्तवः श्रीगुरुभ्यो नमः